नत्वा साम्बं शिवं ब्रह्मनागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषेन्दुशेखरम्। इदानीं शिरोमणि मध्यमकक्ष्या शिरोमणि मध्यमा इति उच्यते, परन्तु मध्यमशिरोमणिः तत्र किं तृतीयं पर्व अस्ति। एतत् तृतीयं पर्व अस्ति। व्याकरणपत्रं परिभाषेन्दुशेखरः अत्र 26 परिभाषातः आरभ्य 38तमपरिभाषापर्यन्तं पाठ्यविषयाः सन्ति। परिभाषाः तत्र 26 परिभाषा अस्ति। स्त्रीप्रत्यये च अनुपसर्जने न इति विद्यते। वस्तुतः इतः पूर्वं ह्यः एव सर्वं पाठितं। तत्र इतः पूर्वं काचन परिभाषा दृश्यते। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणं पाठितं वा? तस्य सारभूतः अर्थः अयमस्ति। पाणिनिसूत्रेषु कुत्रापि यदि कश्चन प्रत्ययः श्रूयते अर्थात् आचार्यपाणिनिना यदि कुत्रापि कश्चन प्रत्ययः निर्दिष्टः विद्यते तर्हि निर्दिष्टस्य प्रत्ययस्य सः प्रत्ययः इति अर्थः न स्वीकर्तव्यः। परन्तु सः यः प्रत्ययः निर्दिष्टः सः प्रत्ययः यस्मात् प्रकृतिभागात् परत्र विहितः सः प्रकृतिभागः आदौ स्यात्, निर्दिष्टः प्रत्ययः अन्ते स्यात् इति एतादृशः समुदायः ग्राह्यः। उदाहरणार्थं सुपी इति निर्दिष्टे सुप् प्रकृत्यादिकसुबन्ते परे इत्यर्थः स्वीकर्तव्यः। तिङि इति निर्दिष्टे तिङ् वस्तुतः सर्वोपि किं कुर्यात्? तिङ् इत्युक्ते तिङ् इत्येव अर्थं स्वीकुर्यात्, परन्तु तथा न। तिङ् प्रकृत्यादिक तिङन्ता इत्यर्थः स्वीकर्तव्यः इति सामान्यतया उक्तं। तस्याश्च प्रत्ययग्रहणपरिभाषा इति तस्याः व्यवहारः एवमस्ति। तादृशनियमः सामान्यतया निर्दिष्टः। इदानीं तावत् तस्य नियमस्य अपवादः अथवा कुत्रचित् निषेधः पठ्यते अनया परिभाषया। तया परिभाषया अंशद्वयं बोधितं। तदाद्यंशः तदन्तांशः इति अंशद्वयं। यदि प्रत्ययः निर्दिश्यते तर्हि प्रत्ययादिकः इत्यर्थः स्वीकर्तव्यः, तत्प्रत्ययान्तः इत्यर्थः स्वीकर्तव्यः। अयमेव संक्षिप्य तदाद्यंशः तदन्तांशः इति शब्दपरतया निर्दिश्यते। अंशः नाम तदादि इति कश्चन शब्दरूपः अंशः। अंशद्वयस्य उपस्थितिः भवति, अंशद्वयम् उपतिष्ठते। तत्र अंशद्वयमध्ये कश्चन अंशः न उपतिष्ठते इति अत्र उच्यते। स्त्रीप्रत्यये च अनुपसर्जने न। अनुपसर्जने स्त्रीप्रत्यये नास्ति इत्युक्ते निषिध्यते। कः निषिध्यते? तदादि अंशः निषिध्यते। प्रत्ययाः बहुविधाः सन्ति। तिङ्प्रत्ययाः, कृत्प्रत्ययाः, सुप्रत्ययाः, तद्धितप्रत्ययाः, एवं रीत्या विकरणप्रत्ययाः इति बहवः प्रत्ययाः सन्ति। तेषां प्रत्ययानां मध्ये स्त्रीप्रत्ययः अपि अन्यतमः। स्त्रीप्रत्ययः नाम यस्य प्रत्ययस्य स्त्री अर्थः सः स्त्रीप्रत्ययः। अथवा स्त्रियाम् इत्यधिकारे ये प्रत्ययाः विहिताः ते सर्वेपि स्त्रीप्रत्ययाः। अवगतम्? स्त्रीप्रत्ययः अपि इदानीम् एतत् परिभाषारीत्या स्त्रीप्रत्ययः द्विविधः इति ज्ञायते। इत्युक्ते उपसर्जनस्त्रीप्रत्ययः, अनुपसर्जनस्त्रीप्रत्ययः इति द्विविधः। किं नाम उपसर्जनं, किं नाम अनुपसर्जनम् इत्युक्ते उपसर्जनम् इति शब्दस्य अप्रधानम् इत्यर्थः। उपसर्जनं नाम गौणम्। उपसर्जनः गौणः, अप्रधानः। तर्हि अनुपसर्जनं न अनुपसर्जनम् इत्युक्ते प्रधानम् इत्यर्थः। एवञ्च
उपसर्जनस्त्रीप्रत्ययः नाम अप्रधानस्त्रीप्रत्ययः, अनुपसर्जनस्त्रीप्रत्ययः नाम प्रधानस्त्रीप्रत्ययः इति गम्यते। अवगतं? भवतु को नाम उपसर्जनस्त्रीप्रत्ययः, को नाम अनुपसर्जनस्त्रीप्रत्ययः कथं ज्ञातुं शक्यते, किम् आधारीकृत्य एतादृशविभागः भवति इति प्रश्ने अयं सारः। यस्य स्त्रीप्रत्ययस्य अर्थः, सर्वस्यापि प्रत्ययस्य स्त्रीप्रत्ययस्य कश्चन अर्थः विद्यते किल, सः अर्थः भवतु पश्यतु, प्रत्ययः इत्युक्ते एकस्मिन् समुदाये एकस्य पदस्य अन्ते एव प्रत्ययः भवेत्, एकस्य पदस्य अन्ते एव प्रत्ययः भवेत्। पश्य, सम्पूर्णस्य पदस्य एकः अर्थः, तस्य सम्पूर्णस्य पदस्य अन्ते यः प्रत्ययः विद्यते तस्य एकः अर्थः। सम्पूर्णस्य पदस्य यः अर्थः तस्मिन् अर्थे यदि स्त्रीप्रत्ययस्य अर्थः गुणीभूतः अप्रधानः भवति तर्हि तादृशस्त्रीप्रत्ययः उपसर्जनस्त्रीप्रत्ययः। इदानीं पश्य, तव गृहे तावत् त्वमेव स्वामी, अस्य गृहे तावत् अयमेव स्वामी, मम गृहे तावत् अहमेव स्वामी। पृथक् पृथक् यदि पश्यामः सर्वस्यापि स्वस्वगृहेषु स्वामित्वं विद्यते। महाविद्यालये सर्वेपि मिलित्वा आगच्छामः, तदानीं तावत् अहमेव स्वामी इति सर्वोपि वक्तुं शक्नोति वा? न। तदानीं चयनं भवति, चयनप्रस्तावः भवति, तदनन्तरम् अयमेव अध्यक्षः छात्राध्यक्षः इति कश्चन चीयते, तदानीं छात्राध्यक्षः एव स्वामी भवति। अवगतं वा? यदि छात्राध्यक्षः स्वामी तर्हि तव गृहे त्वं स्वामी इदानीं कथं जातः? गुणीभूतः, तं प्रति त्वं गुणीभूतः। न अहमपि स्वामी इति वक्तुं न प्रभवसि, अयमपि एवमेव। अवगतं वा? एवमेव एकं पदं विद्यते, सम्पूर्णं पदं विद्यते, तस्य पदस्य अन्ते प्रत्ययः विद्यते, स्त्रीप्रत्ययः विद्यते, स्त्रीप्रत्ययस्य अर्थः विद्यते। सम्पूर्णपदस्य अर्थं प्रति स्त्रीप्रत्ययस्य अर्थः यदि अप्रधानः भवति तर्हि तादृशः स्त्रीप्रत्ययः उपसर्जनस्त्रीप्रत्ययः इति उच्यते। यदि सम्पूर्णस्य पदस्य अर्थं प्रति स्त्रीप्रत्ययस्य अर्थः प्रधानः एव भवति, अप्रधानः न भवति, तर्हि सः अनुपसर्जनस्त्रीप्रत्ययः। अवगतं वा? इदानीं पश्य, इयं पश्यतु, स्त्रीप्रत्ययः वा भवतु अस्त्रीप्रत्ययः वा भवतु, उपसर्जनस्त्रीप्रत्ययः वा भवतु अनुपसर्जनस्त्रीप्रत्ययः वा भवतु, अन्ततो गत्वा सः प्रत्ययः एव। यदि प्रत्ययः निर्दिश्यते तर्हि तदादिः तदन्तः इति अंशद्वयस्य अवश्यम् उपस्थितिः भवत्येव इति अस्माभिः विचिन्त्यते। परन्तु तथा न, यदि स्त्रीप्रत्ययः सः प्रत्ययः किं स्त्रीप्रत्ययः इति पश्य, तत्रापि सः अनुपसर्जनस्त्रीप्रत्ययः वा इति पश्य, तर्हि तादृशप्रत्ययम् उद्दिश्य लक्ष्ये तावत् तादृशप्रत्ययः उपयुज्यते परिष्कर्तुं। वैयाकरणः छात्रः अथवा पण्डितः किं करोति, कस्यचित् सिद्धस्य रूपस्य साधनाय अथवा इष्टस्य रूपस्य साधनाय प्रक्रियां करोति। तदानीं काले प्रक्रियावेलायां यः स्त्रीप्रत्ययः विद्यते तस्य अर्थः समुदाय अर्थं प्रति यदि प्रधानः एव विद्यते, प्रधानः इत्युक्ते तस्य अर्थः न विहन्यते। पश्य, यः अध्यक्षेण चितः, पश्य, यः इदानीं छात्राध्यक्षत्वेन चितः सः स्वगृहेपि स्वामी विद्यते, अत्रापि स्वामी विद्यते, तर्हि तस्य गृहस्वामित्वं तावत् न हतं। तद्वत् प्रत्ययस्य अर्थः समुदायार्थं प्रति यदा गुणीभूतः नास्ति तदानीं किं भवति, तादृशप्रत्ययविषये सूत्रे यः निर्देशः विद्यते तस्य अर्थकरणवेलायां तदादि अंशं त्यजतु, तदन्तांशः एव स्वीक्रियताम्। अवगतं वा? अवगतं सम्पूर्णतया अवगन्तुं न शक्यते, उदाहृत्य एव अवगन्तुं शक्नुमः। इदानीं पश्य, अनुपसर्जने स्त्रीप्रत्यये न इति अन्वयः भवतु। इदानीम् एकम् उदाहरणं पश्यामः। ह्यः सर्वम् उक्तवान् अहं, करीषः इव गन्धः यस्य सः करीषगन्धिः इति एकः। करीषगन्धेः अपत्यं स्त्री इति विद्यते, एवञ्च द्वितीया विद्यते।
तदानीं किं भवति तदानीं श्यङ् इति विकरणप्रत्ययः अणिनोः अनार्षयोः गुरूपोत्तमयोः श्यङ् गोत्रे इति विद्यते श्यङ् इति कश्चन स्त्रीप्रत्ययः स्त्रीप्रत्ययः इति वदामः वस्तुतः सः आदेशः अण् इति इदानीं करीषगन्धेः अपत्यम् इत्युक्ते करीषगन्धिशब्दात् अण् प्रत्ययः भवति करीषगन्धी अण् अस्याम् अवस्थायाम् अण् विद्यते वा आम् अणियोः अनार्षयोः गुरूपोत्तमयोः तर्हि एतादृशस्य कः आदेशः श्यङ् आदेशः तर्हि करीषगन्धी श्यङ् इति विद्यते इदानीं सर्वं कार्यं सर्वं ह्यः एव उक्तम् इदानीं कारीषगन्ध्या किं भवति रूपं कारीषगन्ध्या तर्हि करीषगन्धेः अपत्यं स्त्री कारीषगन्ध्या इति विद्यते इदानीं कारीषगन्ध्या इति इदं कथम् अस्ति इत्युक्ते श्यङन्तं विद्यते कथं विद्यते श्यङन् वस्तुतः कथं विद्यते श्यङ् प्रकृत्यादिकश्यङन्तं विद्यते इत्युक्ते यदा अयं श्यङ् विहितः तदानीं करीषगन्धी इत्येव पूर्वत्र अस्ति अन्यः कोऽपि नास्ति करीषगन्धी इति एतत् अवधित्वेन आश्रित्य एव श्यङ् प्रत्ययः तर्हि कुत्रापि व्याकरणशास्त्रे श्यङ् इति यदि आचार्यः वदेत् निर्दिशेत् तर्हि श्यङ् प्रकृत्यादिकश्यङन्तं किं श्यङ् प्रकृत्यादिकश्यङन्तम् इत्यर्थः कर्तव्यः कारीषगन्ध्या कथम् अस्ति श्यङ् प्रकृत्यादिकश्यङन्ता विद्यते एवञ्च सूत्रे श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति अन्यत् सूत्रं तत् कथं कारीषगन्ध्यायाः पुत्रः किं कारीषगन्ध्यायाः पुत्रः तृतीयः इदानीम् आगतः सम्यक् पश्यामः तदर्थं सूत्रम् आगतं श्यङः श्यङ् विद्यते वा आम् परत्र पुत्रशब्दः अथवा पतिशब्दः विद्यते वा आम् तर्हि श्यङ् इत्यस्य सम्प्रसारणं भवति किं सूत्रं श्यङः सम्प्रसारणम् इदानीं पश्य कारीषगन्ध्या इदानीं एतद् उभयमपि अस्माभिः चिन्तनीयं लक्ष्यं तावत् कारीषगन्ध्या पुत्र इति विद्यते सूत्रं तावत् श्यङः सम्प्रसारणं विद्यते तत्र श्यङ् इति निर्देशः प्रत्ययनिर्देशः तर्हि तत्र श्यङ् इत्यस्य श्यङ् प्रकृत्यादिक श्यङन्त श्यङ् प्रकृत्यादिकश्यङन्त श्यङः इत्युक्ते श्यङ् प्रकृत्यादिकश्यङन्तस्य सम्प्रसारणं भवति इत्यर्थः कारीषगन्ध्या कथं विद्यते श्यङ् प्रकृत्यादिकश्यङन्तं विद्यते अतः तत्र किं कर्तुं शक्यते सम्प्रसारणं भवति सम्प्रसारणं तावत् यणः स्थाने इग् भवति तर्हि कारीषगन्धी इति विद्यते दीर्घः भवति सम्प्रसारणस्य इति कारीषगन्धीपुत्रः जायते परन्तु एतावत् न समाप्तं किञ्चित् शृणु अस्माकं किं रूपम् इष्टम् इत्युक्ते कारीषगन्धीपुत्रः इति रूपम् इष्टं तत् साधितं वा श्रमः अस्ति वा नास्ति क्लेशः एव नास्ति सर्वं सम्पन्नं सर्वं समीचीनतया गच्छति भवतु अन्यत्र क्लेशः भवति अन्यत् किम् इत्युक्ते कारीषगन्ध्या विद्यते किल तत्र करीषगन्धेः स्त्रीद्वयं पुत्रीद्वयं विद्यते चिन्तय द्वे पुत्र्यौ स्तः तत्र एका तावत् अतीव उत्तमा विद्यते तस्याः विशेषणं दीयते परमाचासौ कारीषगन्ध्या च परमकारीषगन्ध्या इति कर्मधारयसमासः कृतः एका तावत् सामान्यकारीषगन्ध्या कारीषगन्ध्या इति अन्या तावत् परमकारीषगन्ध्या इति विद्यते इदानीं परमकारीषगन्ध्यायाः पुत्रः इति एकः विग्रहः कारीषगन्ध्यायाः पुत्रः इति अन्यः विग्रहः इदानीं सूत्रं पश्य सूत्रस्य सञ्चारं कुरु सूत्रं कथं विद्यते श्यङः इति विद्यते तर्हि श्यङः इत्यस्य वस्तुतः तत्परिभाषारीत्या का परिभाषा प्रत्ययग्रहणे यस्मात् सः इति तत्परिभाषारीत्या यदि पश्यामः श्यङ् प्रकृत्यादिकश्यङन्तस्य एव सम्प्रसारणं भवति उभयोर्मध्ये श्यङ् प्रकृत्यादिकश्यङन्तं किमस्ति कारीषगन्ध्या एव अस्ति परमकारीषगन्ध्या श्यङ् प्रकृत्यादिकश्यङ् यतः किं कारणम् इत्युक्ते पश्य श्यङ् इत्यत्र श्यङ् प्रत्ययः यदा उत्पद्यते यदा विधीयते तदानीं तदानीं करीषगन्धी इत्येव आसीत् परमशब्दस्य योजनं नासीत् यस्मात् प्रत्ययः विहितः इत्युक्ते प्रत्ययस्य उत्पत्तिवेलायां पूर्वत्रयः विद्यते स एव ग्राह्यः आदित्वेन स एव ग्राह्यः अन्तत्वेन अयमेव ग्राह्यः तर्हि
करीषगन्ध्येः अपत्यं स्त्री इति कथनवेलायां करीषगन्धी इति प्रकृतिभागादेव श्यङ् आगच्छति, अण् आगच्छति, अणः स्थाने श्यङ् भवति, तत् उक्तं मया सर्वम् उक्तम्, अवगच्छसि वा? इति कारीषगन्ध्या इति विद्यते। एवञ्च शङ् प्रकृत्यादिकशङ्गन्तं कारीषगन्ध्या एव, परमकारीषगन्ध्या तथा नास्ति। एवञ्च अनेन सूत्रेण यदा सम्प्रसारणं विधीयते तत्तावत् कारीषगन्ध्या इत्यत्र एव सम्प्रसारणं भवति, कारीषगन्धीपुत्रः इति समीचीनं भवति। परमकारीषगन्ध्या पुत्रः इत्यत्र तावत् सम्प्रसारणं न भवति, परन्तु अस्माकम् इष्टं तत्, तत्रापि सम्प्रसारणं दीर्घः एतत् सर्वम् इष्टं, किं कर्तुं शक्नुमः इति, तदर्थम् इयं परिभाषा आगच्छति। क्षणं तिष्ठ, उभयत्र पश्य, स्त्रीप्रत्ययः तत्र निर्दिश्यते, तस्य अर्थः प्रधानः विद्यते वा अप्रधानः विद्यते वा? पश्य, परमकारीषगन्ध्या इत्युक्ते अपि शङ् शब्दस्य स्त्री एव अर्थः, कारीषगन्ध्या इत्युक्ते अपि शङ् प्रत्ययस्य स्त्री एव अर्थः। इत्युक्ते परमकारीषगन्ध्या इति समुदायस्य यः अर्थः तम् अर्थं प्रति शङः अर्थः न हन्यते। कारीषगन्ध्या इत्यत्रापि स एव अर्थः, अवगच्छसि वा? एवञ्च उभयत्र शङ् प्रत्ययः स्त्रीप्रत्ययः कथमस्ति, अनुपसर्जनः अस्ति इति कारणात् अनुपसर्जनस्त्रीप्रत्ययविषये तदाद्यंशः त्यक्तव्यः। कः अभिप्रायः? तत्सूत्रं विद्यते किल, शङः सम्प्रसारणम् इति। तत्र शङ् इत्यस्य अर्थकरणवेलायाम् इतः पूर्वम् अस्माभिः किं कृतं, शङ् प्रकृत्यादिकशङन्तस्य इति कृतं किल, तत्र शङ् तदाद्यंशः त्यक्तव्यः। तर्हि सूत्रस्य अयमर्थः, शङन्तस्य सम्प्रसारणं पुत्रपत्योः तत्पुरुषे। शङन्तं किम् अस्ति? परमकारीषगन्ध्या इत्यपि शङन्तं, कारीषगन्ध्या इत्यपि शङन्तमेव। अयं भेदः, परमकारीषगन्ध्या इत्यस्य तदादित्वं नास्ति, कारीषगन्ध्या इत्यस्य तदादित्वम् अस्ति। इदानीम् अस्माभिः किं कृतम्, उभयत्र शङ् तदादि अंशः त्यक्तः। तर्हि सूत्ररीत्या किम् अपेक्षते, शङन्तत्वम् अपेक्षते, तत्तु उभयत्र समानं विद्यते। तर्हि उभयत्र कः भवति, सम्प्रसारणं भवति। किं भवति, कम्प्रसारणं भवति, दीर्घः भवति। एवञ्च परमकारीषगन्धीपुत्रः कारीषगन्धीपुत्रः इति समानं भवति। अवगतम्? अन्यः संशयः, सर् अनुपसर्जने इति पदं किमर्थं? स्त्रीप्रत्यये सर्वेषु अपि स्त्रीप्रत्ययेषु तदाद्यंशः मास्तु इति लिख्यताम्। अनुपसर्जनस्त्रीप्रत्यये किमर्थं लिख्यते इत्युक्ते, न पश्य, यदि कुत्रापि अस्य शङ् प्रत्ययस्य अर्थः अप्रधानः भवति, उपसर्जनरूपः भवति, तदानीं तदाद्यंशः अवश्यं स्वीकर्तव्यः एव। तत् कथम्? इदानीं कारीषगन्ध्या इति एका अस्ति, कारीषगन्ध्याम् अतिक्रान्ता अन्या काचन स्त्री विद्यते। इदानीं प्रथमपुत्र्याः नाम परमकारीषगन्ध्या इति, द्वितीयपुत्र्याः नाम केवलं कारीषगन्ध्या इति। पारिपार्श्विका काचन अस्ति, समीपगृहे काचन स्त्री विद्यते, सा येनां कारीषगन्ध्याम् अतिक्रान्ता विद्यते, केनापि प्रकारेण अतिक्रान्ता, अङ्काः अधिकतया प्राप्ताः 10th मध्ये अथवा +2 मध्ये, अतः कारीषगन्ध्याम् अतिक्रान्ता इति विद्यते। तस्याः किं नाम, अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति, तेन किं भवति, अतिकारीषगन्ध्या किं भवति, तस्याः नाम किम्, अतिकारीषगन्ध्या। तस्याः कश्चन पुत्रः अतिकारीषगन्ध्यायाः पुत्रः। अवगतम्? इदानीं परमकारीषगन्ध्यायाः इत्यत्रापि परमकारीषगन्ध्या इति शङ् विद्यते, कारीषगन्ध्यायाः पुत्रः इत्यत्रापि कारीषगन्ध्या इत्यत्र शङ् विद्यते, अतिकारीषगन्ध्यायाः पुत्रः इत्यत्रापि शङ् इत्यत्र शङ् विद्यते कारीषगन्ध्या इत्यत्र। परन्तु प्रथम उदाहरणद्वये तावत् शङ् प्रत्ययस्य यः अर्थः सः तथैव विद्यते। शङ् प्रत्ययस्य कः अर्थः, अपत्यं स्त्री इत्यर्थः। करीषगन्धेः अपत्यं स्त्री इत्यर्थे एव अण् प्रत्ययस्य स्थाने शङ् विहितः। एवञ्च शङ् प्रत्ययस्य कः अर्थः, अपत्यं स्त्री इत्यर्थः। अपत्यस्त्रीरूपः अर्थः उभयत्र प्रधानः विद्यते। तत्र पश्य, अतिकारीषगन्ध्या इत्युक्ते शङ् प्रत्ययस्य यः अर्थः
करीषगन्धेः अपत्यं स्त्री इति अयम् अर्थः विद्यते किल अयम् अर्थः तावत् अप्रधानीभूतः इदानीं कस्याः प्राधान्यं तृतीयायाः प्राधान्यम् अतिकारीषगन्ध्या आगच्छति इत्युक्ते पारिपार्श्विका एव आगच्छति करीषगन्ध्येः स्त्री तावत् गृहे एव तिष्ठति एवञ्च अतिकारीषगन्ध्या इत्यत्र शङ् प्रत्ययस्य अर्थः कथं विद्यते उपसर्जनं विद्यते अप्रधानं विद्यते प्रधानं नास्ति इदानीं किम् उक्तं स्त्री सर्वेषु अपि स्त्रीप्रत्ययेषु तदाद्यंशः त्यक्तव्यः इति न प्रधानीभूतस्त्रीप्रत्ययविषये एव तदाद्यंशः त्यक्तव्यः तर्हि किमा जातम् अप्रधानीभूतस्त्रीप्रत्ययविषये तदाद्यंशः भवत्येव इति तर्हि पश्य वैयाकरणः किं करोति अतिकारीषगन्ध्यायाः पुत्रः तत्र अलौकिकविग्रहवाक्यम् अतिकारीषगन्ध्या ङस् पुत्र सु तदनन्तरं सुब्लुक् अतिकारीषगन्ध्या प्लस् पुत्र इति अस्ति इदानीं सम्प्रसारणं कर्तव्यं वा न वा इति वैयाकरणस्य भ्रमः इदानीं परिभाषा किं वदति तत्र शङ् प्रत्ययस्य वास्तविकः यः अर्थः सः अप्रधानः अस्ति तर्हि एतत् सूत्रं विद्यते शङ् सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे एतत् सूत्रम् अत्र प्रवर्तते वा न वा अनेन सूत्रेण अत्र सम्प्रसारणं कर्तुं शक्यते वा न वा यथा वा परमकारीषगन्धीपुत्रः कारीषगन्धीपुत्रः इति सर्वत्र सम्प्रसारणं दीर्घम् इत्यादिकं कृतं तद्वत् तत्रापि सम्प्रसारणं कर्तुं शक्यते वा इति तव किम् इच्छा तव किम् अपेक्षा विद्यते कर्तुं शक्यते वा न वा इति तर्हि सा तत्सूत्रम् एतादृशलक्ष्यविषये यदा प्रवर्तते तर्हि तत्र शङ् शब्दस्य तदाद्यंशः स्वीकर्तव्यः त्यक्तव्यः न स्वीकर्तव्यः सत्यम् अतिकारीषगन्ध्या इत्यत्र तदाद्यंशः त्यक्तव्यः इति नास्ति तर्हि तदाद्यंशः स्यात् तर्हि शङ् प्रकृत्यादिक शङन्तस्य शङ् प्रकृत्यादिकशङन्तस्य सम्प्रसारणम् इति इदानीं पश्य अतिकारीषगन्ध्या विद्यते तत् किं शङ् प्रकृत्यादिकशङन्तं नास्ति यतः अतिकारीषगन्ध्या इति यद्यपि समुदायः तस्मात् समुदायात् परत्र एव पुत्रशब्दः विद्यते इदानीं प्रकृतिभा वस्तुतः अस्माकं यथा वा एकं विद्यते ज़ीरो द्वयं विद्यते तत्र क्रीडया पार्श्वे अन्यत् ज़ीरो आड् कृतं किं सर्वं वाल्यू समानं भवति वा भिन्नं भिन्नं महान् भेदः भवति किल तद्वदेव व्याकरणशास्त्रे यस्मात् समुदायात् परत्र कश्चन प्रत्ययः अथवा किञ्चित् कार्यं क्रियते स एव समुदायः जागरूकतया अस्माभिः स्वीकर्तव्यः अवधित्वेन एवञ्च पुत्रशब्दः कस्मात् परत्र विद्यते अतिकारीषगन्ध्या इत्यस्मात् परत्र विद्यते अत्र अतिकारीषगन्ध्या इति अंशस्य शङ् प्रकृत्यादिकशङन्तत्वं विद्यते वा नास्ति यतः अतिकारीषगन्ध्या इत्यत्र शङ् तावत् कारीषगन्ध्या इति एतत् उपरि एव विहितम् अति तदानीम् अति इति शब्दः एव नासीत् अतः अतिकारीषगन्ध्या इत्यस्मात् परत्र पुत्र विद्यते अतिकारीषगन्ध्या इत्यस्य सम्प्रसारणं कर्तव्यम् इति तव इच्छा विद्यते यस्य शब्दस्य सम्प्रसारणं कर्तव्यम् इति तव इच्छा विद्यते तस्य शब्दस्य शङ् प्रकृत्यादिकशङन्तत्वं नास्ति यस्य तावत् शङ् प्रकृत्यादिकशङन्तत्वं विद्यते सः शब्दः तावत् पुत्रशब्दप्रवृत्त्यर्थं निमित्तं नास्ति एवञ्च सम्प्रसारणं न भवति इति सिद्धान्तः तर्हि तत्र अतिकारीषगन्ध्यापुत्रः कथं रूपम् एवं भवति तर्हि एतत् कथं भवति इत्युक्ते इदानीं सिद्धान्ततया वदामि शङसम्प्रसारणम् अस्माभिः किं कर्तव्यम् एकं सूत्रं पठामः शङसम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति पठामः तत्र शङ् इति स्त्रीप्रत्ययः वा इति अस्माभिः आलोचनीयम् तर्हि तत्रैव अस्माभिः एवं निर्णयः कर्तव्यः अयं च शङ् प्रत्ययः कदाचित् प्रधानः भवति कदाचित् अप्रधानः भवितुमर्हति एवञ्च अस्माभिः कथं निर्णयः कर्तव्यः इत्युक्ते अप्रधान शङ् विषये तदाद्यंशं योजयित्वा अर्थः वर्णनीयः प्रधानस्त्रीप्रत्ययविषये तदाद्यंशं त्यक्त्वा अर्थः वर्णनीयः इति अस्माभिः तर्हि एवम् अहमेव वदामि तस्य द्वौ अर्थौ सम्भवतः अप्रधान
श्यङः पश्य श्यङः सम्प्रसारणम् इत्यस्य अप्रधान श्यङ् प्रकृत्यादिक श्यङन्तस्य सम्प्रसारणं भवति कथम् अप्रधान श्यङ् प्रकृत्यादिक श्यङन्तस्य एव सम्प्रसारणं भवति इदानीम् अतिकारीषगन्ध्या इति तत्रैव अप्रधानं विद्यते परन्तु तस्य समुदायस्य शङ् प्रकृत्यादिक शङन्तत्वं नास्ति इति कृत्वा तत्र सम्प्रसारणं न भवति अन्यत् द्वितीयः अर्थः कथं वर्णनीयः इत्युक्ते प्रधान शङ् प्रकृत्यादिक शङन्तस्य इति न वक्तव्यं प्रधान शङन्तस्य इत्युक्ते पूर्वे तावत् बहवः शब्दाः योजयितुं शक्यन्ते परन्तु अन्ते शङ् प्रत्ययः एव स्यात् इति तात्पर्यम् एवञ्च प्रधानश्यङन्तस्य सम्प्रसारणं भवति पुत्रपत्योस्तत्पुरुषे अप्रधानश्यङ् प्रकृत्यादिकश्यङन्तस्य सम्प्रसारणं भवति द्वौ दोषः अवगतं वा एवं रीत्या सर्वत्र अस्माभिः अर्थः वर्णनीयः परिभाषां पठ ननु एवं परमकारीषगन्धीपुत्र इत्यत्र एव इत्यत्र इव अधिकारीषगन्ध्यापुत्रः इत्यत्र शङः सम्प्रसारणं पुत्रपत्योः इति स्यात् अतः अवगतं वा यदि एवं प्रत्ययग्रहणपरिभाषा एव अस्माभिः एतावत्पर्यन्तम् आदृता सा एव परिभाषा यदि सर्वत्र समानरूपेण प्रसरेत् तर्हि प्रकृते स्त्रीप्रत्ययविषयेपि सा परिभाषा प्रवर्तते सर्वत्र प्रवर्तते तर्हि सर्वत्र विना भेदमेव विना सर्वत्र तत्प्रकृत्यादिक तदन्त इत्येव अर्थः तर्हि परमकारीष किं परमकारीषगन्धीपुत्र इत्यत्र किम् अवतारिकां पठ ननु एवं परमकारीषगन्धीपुत्र इत्यत्र इव अधिकारीषगन्ध्यापुत्र इत्यत्र शङः सम्प्रसारणं तदपि तथापि न वक्तव्यम् अहम् एवं चिन्तये कारीषगन्धीपुत्रः परम इति त्यजतु कारीषगन्धीपुत्रः इत्यत्र इव कारीषगन्धीपुत्रः इत्यत्र इव अतिकारीषगन्ध्यापुत्रः इत्यत्रापि सम्प्रसारणं स्यात् किञ्च अथवा परमकारीषगन्धीपुत्रः किं कः संशयः इदानीं तत्प्रकृत्यादिक तत्प्रत्ययान्तं यदि स्वीक्रियते तर्हि अधिकारीषगन्धीपुत्र इत्यत्र कथं सम्प्रसारणं स्यात् सत्यं परम इति त्यजतु न तत्प्रकृत्यादिकं नास्ति कस्य अधिकारीषगन्धीपुत्र इत्यत्र किम् अतिपदम् अनन्तरम् आगतमस्ति तस्य अधिकारीषगन्ध्या अहं वदामि यदा अवतारिकां तत् त्यजतु इदानीं संशयः तत्र परमकारीषगन्धीपुत्रः इत्यत्र इव अतिकारीषगन्ध्यापुत्रः इत्यत्रापि सम्प्रसारणं स्यात् इत्येव किल अस्ति तत् त्यजतु अहम् अन्यथा वदामि इदानीं पश्य ननु एवमपि एवम् अवतारिकां स्वीकुरु ननु एवमपि कारीषगन्धीपुत्रः परमशब्दमपि त्यज अतिशब्दमपि त्यज कारीषगन्धीपुत्रः इत्यत्र इव अतिकारीषगन्ध्यापुत्रः किम् इत्युक्ते अधिकारीषगन्ध्या इत्यत्र शङ् प्रत्ययः अस्ति तर्हि तत्र शङ् प्रत्यादिक किं शङ् प्रत्यादिक शङ् प्रत्यान्तं तत्र न आगच्छति खलु तत्र कारीषगन्ध्या इत्यस्य तु अस्ति एवं स्यात् एवं वक्तव्यं ननु एवमपि कारीषगन्धीपुत्रः इत्यत्र इव परमकारीषगन्धीपुत्रः इत्यत्र शङ् न स्यात् अवगतं वा कारीषगन्धीपुत्रः इत्यत्र कः श्रूयते सम्प्रसारणं श्रूयते तत्र सम्प्रसारणं भवेत् परन्तु परमकारीषगन्धीपुत्रः इत्यत्र सम्प्रसारणं न भवेत् एकः विषयः किं कारणम् इतः पूर्वं का परिभाषा अस्माभिः एतावत्पर्यन्तं ज्ञाता परिभाषा का अस्ति इत्युक्ते प्रत्यग्रहणपरिभाषाम् एव वयं जानीमः अन्यत् किमपि न जानीमः तादृशस्थित्यां सर्वत्रापि प्रत्ययादिक तत्प्रत्ययान्तस्य इति बोधः विद्यते एवञ्च कारीषगन्धीपुत्रः इत्यत्र तस्य तत्प्रकृत्यादिक तदन्तत्वं विद्यते इति सम्प्रसारणं भवेत्
परमकारिषगन्धीपुत्रः इत्यत्र तत्प्रकृत्यादिक तदन्तत्वं न भवेत्, तत्तावत् भवितव्यं। तर्हि किं कर्तव्यं? तदाद्यंशः त्यक्तव्यः, तदर्थम् एका परिभाषा आवश्यकी। सर्वत्र च त्यक्तुं न शक्यते, इति कृत्वा अनुपसर्जने इति भवति। तदनन्तरम् इदानीं प्रथम अवतारिका एवं भवति। कारीषगन्धीपुत्रः इत्यत्र यथा वा सम्प्रसारणं श्रूयते तादृशसम्प्रसारणं परमकारिषगन्धीपुत्रः इत्यत्र न सिद्ध्येत्। तत्सिद्धये आह स्त्रीप्रत्यये च अनुपसर्जनेन इति। अन्यत् किं, परमकारीषगन्धीपुत्रः इत्यत्र यथा वा सम्प्रसारणं तथा एव अतिकारीषगन्ध्यापुत्रः इत्यत्रापि सम्प्रसारणं स्यात्। अत आह स्त्रीप्रत्यये च अनुपसर्जनेन। अवगतं वा? एतत् काकुः इति उच्यते। अत्र कथं विद्यते, ननु एवमपि परमकारीषगन्धीपुत्रः इत्यत्र इव अतिकारीषगन्ध्यापुत्रः इत्यत्रापि सम्प्रसारणं स्यात् इत्युक्ते कः अभिप्रायः? स्त्रीप्रत्यये च अनुपसर्जने इति अनुपसर्जनपद अभावे। अनुपसर्जनमिति पदं नास्ति, स्त्रीप्रत्यये च न इत्येव अस्ति। तर्हि स्त्रीप्रत्यये तदादिनियमः नास्ति इति सिद्धान्त अर्थः भवति। तर्हि परमकारीषगन्धी इत्यत्र यथा वा सम्प्रसारणं तद्वत् अधिकारीषगन्ध्या इत्यत्रापि सम्प्रसारणं स्यात्। तदर्थं परिभाषायाम् अयम् अंशः। एवञ्च इयम् अवतारिका अनुपसर्जने इति अंशस्य अवतारिका। अस्यां परिभाषायां सम्पूर्णपरिभाषाया यद्यपि सम्पूर्णपरिभाषायाः अवतारिकात्वेन पठिता विद्यते इयं पङ्क्तिः, तथापि वस्तुतः तत्र अनुपसर्जने इति अंशस्य महत्वबोधनाय एवम् आगतम्। सामान्यतया उभयोः मिलित्वा किं वक्तुं शक्यते इत्युक्ते, परमकारीषगन्धीपुत्रः इत्यत्र यथा सम्प्रसारणं तादृशसम्प्रसारणं कारीषगन्धीपुत्रः इत्यत्र इव परमकारीषगन्धीपुत्रः इत्यत्र सम्प्रसारणं न सिद्ध्येत्। किञ्च परमकारीषगन्धीपुत्रः इत्यत्र यथा सम्प्रसारणं तादृशसम्प्रसारणम् अतिकारीषगन्ध्यापुत्रः इत्यत्रापि स्यात्। एकत्र अतिव्याप्तिवारणाय परिभाषा आवश्यकी, अन्यत्र तावत् अव्याप्तिवारणाय परिभाषा आवश्यकी। अवगतं वा? उपरि पठ। इदानीं सर्वं पाठितं। स्त्री अनुपसर्जने, स्त्रीप्रत्यये अनुपसर्जने विद्यते, सप्तमी विद्यते, सप्तम्याः विषयत्वमर्थः। एवञ्च स्त्रीप्रत्यये विषये अनुपसर्जनस्त्रीप्रत्यये विषये इत्यर्थः वक्तव्यः। यः स्त्रीप्रत्ययः स्त्रियं प्राधान्येन तत्र तदादिनियमो न। कुत्र? कारीषगन्ध्या इत्यत्रापि शङ्प्रत्ययः स्त्रियं प्राधान्येन वदति। परमकारीषगन्ध्यापुत्रः इत्यत्रापि शङ्प्रत्ययः स्त्रियं प्राधान्येन वदति। अतिकारीषगन्ध्यापुत्रः इत्यत्र शङ् तावत् स्त्रियं प्राधान्येन न वदति। पश्य, तत्रापि शङ्प्रत्ययः त्रिष्वपि स्थानेषु शङ्प्रत्ययस्य स्त्री एव अर्थः, परन्तु समुदायार्थे अयमर्थः निलीनः भवति। समुदायार्थं प्रति अयमर्थः विशेषणं भवति। कथं भवति? विशेषणं भवति। तादृशस्य अनुपसर्जनम् इति उपसर्जनमिति नाम। यस्तु अप्राधान्येन न आह तत्र तदादिनियमः अस्ति एव इत्यर्थः। यस्तु अपराधेन आह कुत्र? अतिकारीषगन्ध्या इत्यत्र शङ्प्रत्ययस्य अर्थः स्त्रीप्रत्ययः तावत् अप्रधानः, तत्र तदादिनियमः अस्ति एव। समाप्तं वा? प्रत्यासत्या यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनयन् तदर्थं अनुपसर्जनत्वम् एव एतत् परिभाषा प्रवृत्तौ निमित्तम्। इत्युक्ते इदानीं पश्य, सूत्रं किमस्ति? शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति। तर्हि पुत्रशब्दः अथवा पतिशब्दः परत्र स्यात्, तदानीं
यस्य शङन्तत्वं यस्य समुदायस्य शङन्तत्वं साधनीयं तादृशसमुदायार्थं प्रति शङ् प्रत्ययार्थस्य प्राधान्यं विद्यते वा न वा इत्येव अस्माभिः विचिन्तनीयं। वस्तुतः अयम् अर्थः अन्यम् अर्थं प्रति वस्तुतः कदाचित् अप्रधानः भवितुमर्हति। तादृशस्थलम् अस्माभिः न चिन्तनीयं। प्रत्यासत्या यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयम् पश्य तत्र कारीशगन्ध्या पुत्र परमकारीशगन्ध्या पुत्र अतिकारीशगन्ध्या पुत्र सूत्रमस्ति। पुत्रशब्दे परे श्यङः इत्युक्ते शङन्तत्वम् आनेयं कस्य प्रथमं कारीशगन्ध्या इत्यस्य शङन्तत्वम् आनेयं। द्वितीय उदाहरणे तावत् परमकारीशगन्ध्या इत्यस्य शङन्तत्वम् आनेयं। तृतीय उदाहरणे तावत् अतिकारीशगन्ध्या इत्यस्य शङन्तत्वम् आनेयं। तादृश कारीशगन्ध्या परमकारीशगन्ध्या अतिकारीशगन्ध्या इति एतादृश अर्थेषु एतेषां ये अर्थाः सन्ति एतान् अर्थान् प्रति शङन्तार्थस्य प्राधान्यं वा अप्राधान्यं वा अस्माभिः चिन्तनीयम्। अयम् अन्यमर्थं प्रति अयमर्थः प्रधानः वा भवतु अप्रधानः वा भवतु तत्र अस्माकं चिन्ता मास्तु। अवगतं वा? इदानीम् एतेषां त्रयाणां शङन्तत्वम् एतेषां त्रयाणां ये अर्थाः सन्ति तान् अर्थान् प्रति शङन्तार्थस्य प्राधान्यम् अप्राधान्यम् इति चिन्तयामः तर्हि प्रथम उदाहरणद्वये शङर्थस्य प्राधान्यं विद्यते। तृतीय उदाहरणे तावत् शङर्थस्य अप्राधान्यं विद्यते। एवं रीत्या चिन्तनीयम्। एवम् अर्थकरणे किं बीजम् इत्युक्ते प्रत्यासित्यन्यायः। कः न्यायः? प्रत्यासित्यन्यायः। प्रत्यासित्यन्यायः इत्युक्ते समीपे यद्विद्यते तदेव किल आधारीकृत्य वयं निर्णयं कुर्मः। मूर्ख इति अहं वदामि। कः मूर्खः? तत्र तृतीयकक्षायां कोऽपि अस्ति सः मूर्खः वा? तम् अहं भर्त्सितवान् वा? न। प्रत्यासित्यन्यायः। मूर्ख इत्युक्ते अस्य कोपः भवति। किम् इत्युक्ते प्रत्यासित्यायं स्वीकृतवान्। अहमेव समीपे आसक्तिः इत्युक्ते सामीप्यम् इत्यर्थः। अहमेव समीपे तिष्ठामि अतः मूर्ख इति मामेव अयं भर्त्सितवान् स्यात् इति कृत्वा कोपः आगच्छति। अत्र अहं पृच्छामि कथं वा त्वामेव भर्त्सितवान् कथं वा निर्णयः कृतः त्वया इत्युक्ते अहमेव समीपे तिष्ठामि। इदमेव किमुच्यते? प्रत्यासित्यन्यायः। तद्वत् यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयं तदर्थं प्रत्येव स्त्रीप्रत्ययार्थस्य प्राधान्यम् अप्राधान्यं वा चिन्तनीयम्। प्रत्यासत्य यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयं तदर्थं प्रति अनुपसर्जनत्वम् एव एतत् परिभाषा प्रवृत्तौ तेन तादृशस्थले एव इयं परिभाषा प्रवर्तते। तेन अतिराजकुमारी इत्यादौ राजकुमारी शब्दार्थस्य अतिशब्दार्थं प्रति उपसर्जनत्वेपि तदर्थं प्रति अनुपसर्जनत्वात् तदादिनियमाभावेन ह्रस्वसिद्धिः। बहु वक्तव्यमस्ति तत्र। इदानीं कुमारी इति एकः शब्दः, राजकुमारी इति द्वितीयः, अतिराजकुमारी इति तृतीयः। एवं क्रमेण अस्माभिः एवं इतः पूर्वं कारीशगन्ध्या परमकारीशगन्ध्या अतिकारीशगन्ध्या इति यथा वा उक्तं तथा एव। पश्य कुमारी इति विद्यते। कुमारी कथं विद्यते? कुमारी इत्यत्र वयसि प्रथमे इति सूत्रेण ङेष् प्रत्ययः इ इति प्रत्ययः श्रूयते। स च स्त्री प्रत्ययः। स च वयसि प्रथमे इति ङेष्। इदानीं कुमारी इति विद्यते। कुमारशब्दात् कुमार इति प्रातिपदिकं सम्यक् शृणु। कुमार इति प्रातिपदिकं। यदा ङेष् प्रत्ययः, ङेष् इति स्त्री प्रत्ययः, यदा ङेष् प्रत्ययः उत्पद्यते तदानीं प्रकृतिभागः कः? कुमार इति। कुमार इति तत् निमित्तीकृत्य एव ङेष् प्रवृत्तः। इदानीं कार्यं सर्वं कृतं कुमारी इति जातम्। एवमस्ति।
इदानीं कुत्रापि स्त्री इत्युक्ते स्त्रीप्रत्ययः इत्युक्ते किं कीदृश अर्थः अस्माभिः स्वीकर्तव्यः स्त्रीप्रकृत्यादिक स्त्रीप्रत्ययान्तः स्वीकर्तव्यः कुमारी कथं विद्यते स्त्रीप्रकृत्यादिकः विद्यते स्त्रीप्रत्ययान्तः विद्यते कुमारी शब्दः अवगतं वा अवगतं राजकुमारी इति एकः शब्दः विद्यते राज्ञः कुमारी राजकुमारी इति विद्यते इदानीं पश्य कुत्रापि सूत्रे स्त्रीप्रत्ययः इति निर्दिश्यते तत्र अस्माभिः कः अर्थः स्वीक्रियते स्त्रीप्रत्ययादिक स्त्रीप्रत्ययान्तः राजकुमारी इति शब्दः स्त्रीप्रकृत्यादिक भवति वा न किं कारणम् इत्युक्ते कुमारशब्दात् ङीष् प्रत्यये कुमारी इति निष्पन्नं तद् निष्पत्ति अनन्तरमेव राजशब्दः आगच्छति राज्ञः कुमारी राजकुमारी इति इदानीं सूत्रे स्त्रीप्रत्ययः तत्र किमपि सूत्रं नास्ति अहं प्रथमं सौलभ्यार्थम् एवं वदामि तदनन्तरम् अन्यत् परिष्करोमि स्त्रीप्रत्ययः इति निर्दिश्यते तर्हि स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तः इत्यर्थः स्वीकर्तव्यः अस्माभिः स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तः कः विद्यते अत्र कुमारी विद्यते राजकुमारी तथा नास्ति यतः ङीष् प्रत्ययप्रवृत्तिवेलायां कुमारशब्दः एव आसीत् राजशब्दः नासीत् एवञ्च स्त्रीप्रकृत्यादिकः स्त्रियन्तः इति कुमारी एव राजकुमारीं गृहीतुं न शक्नुमः नैव शक्नुमः इदानीं पश्य इयं परिभाषा आगच्छति स्त्रीप्रत्यये च अनुपसर्जनेन एवं मास्तु लक्ष्ये यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वं त्वया आनेयं विद्यते यः समुदायः स्त्रीप्रत्ययान्तत्वेन तव इष्टः अभिमतः विद्यते त्वया साधनीयः विद्यते तत्र स्त्रीप्रत्ययस्य अर्थः प्रधानः वा अप्रधानः वा इति चिन्तयतु इदानीम् अस्माकं का इच्छा विद्यते राजकुमारी इति शब्दः स्त्रीप्रत्ययान्तः इति वक्तव्यं राजकुमारी शब्दस्य कः अर्थः कस्यचित् राज्ञः पुत्री इत्यर्थः अत्र पश्य राजकुमारी आगच्छति इत्युक्ते राजा आगच्छति अथवा पुत्री आगच्छति कः आगच्छति पुत्री एव आगच्छति एवञ्च कुमारी इत्यत्र ङीष् प्रत्ययस्य अर्थः सः अर्थः प्रधानः एव विद्यते समुदायार्थं प्रति सः अप्रधानः नास्ति प्रधानः एव अस्ति इत्युक्ते अनुपसर्जनमस्ति अनुपसर्जनस्त्री एवं लक्ष्यमस्ति अनुपसर्जनस्त्रीप्रत्ययविषये तावत् स्त्रीप्रत्ययः इति उक्तं किल तत्र स्त्रीप्रकृत्यादिकस्त्रियन्त इति आवश्यकता नास्ति स्त्रीप्रत्ययान्तः इत्येव तर्हि कुमारी शब्दोपि स्त्रीप्रत्ययान्तः राजकुमारी शब्दोपि स्त्रीप्रत्ययान्तः अवगतं वा तर्हि एकं सूत्रं विद्यते गोस्त्र्योरुपसर्जनस्य पश्य किं सूत्रं तत्र स्त्री इति शब्दः विद्यते स्त्री इत्युक्ते स्त्रीप्रत्ययः स्त्री इत्युक्ते गोस्त्र्योः उपसर्जनस्य इति विद्यते स्त्री इति विद्यते स्त्रीप्रत्ययस्य इति अर्थं स्वीकुरु तदानीमेव किं पूर्णता भवति स्त्रीप्रत्ययस्य कीदृशस्त्रीप्रत्ययस्य पश्य स्त्रीप्रत्ययस्य इति विद्यते किल तत्र तस्य स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तस्य इत्यर्थः स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तः यदि उपसर्जनरूपः विद्यते तर्हि तस्य शब्दस्य ह्रस्वः भवति इदानीं पश्य बहूनि उदाहरणानि अस्माभिः चिन्तनीयानि कुमारी इति विद्यते तत् कथं विद्यते स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तं विद्यते राजकुमारी इति विद्यते तत् स्त्रीप्रकृत्यादिकस्त्रीप्रत्ययान्तं नास्ति तथापि इयं परिभाषया किं साधितं तदाद्यंशः त्यक्तव्यः इति एवञ्च राजकुमारी इति तावत् स्त्रीप्रकृत्यादिकस्त्रियन्तं नास्ति तथापि स्त्रियन्तं विद्यते इति स्वीकृतम् एवमस्ति अन्यत् उदाहरणं कुमारी विद्यते कुमारीं काचन अतिक्रान्ता विद्यते कुमारी विद्यते
मम गृहे या कुमारी विद्यते तां कुमारीम् अतिक्रान्ता विद्यते अन्या कुमारी बहून् अङ्कान् प्राप्य सा प्रथमस्थाने तिष्ठति इति चिन्तय तर्हि तस्याः किं नाम अतिराजकुमारी इति नाम किं नाम अथवा मम कुमारीम् अतिक्रान्तः कश्चन पुरुषः विद्यते किं कश्चन पुरुषमेव चिन्तय तदानीमेव सौलभ्यं भवति तर्हि तस्य पुरुषस्य किं नाम इत्युक्ते अतिराजकुमारिः किं नाम अतिराजकुमारिः कथम् अत्र ह्रस्वः आगतः इत्युक्ते तां कथां वदामि सम्यक् शृणु अतिकुमारी विद्यते किल इदानीं सूत्रं किं गोस्त्र्योरुपसर्जनस्य इति स्त्री इति विद्यते वदति स्त्रीप्रकृत्यादिकस्त्र्यन्तं विद्यते किल स्त्रीप्रकृत्यादिकस्त्र्यन्तस्य समुदायस्य यः अर्थः विद्यते सः अर्थः समुदाय अर्थं प्रति यदि अप्रधानः तर्हि तस्य शब्दस्य ह्रस्वः भवति पश्य अतिकुमारी इति विद्यते कुमारी शब्दः स्त्रीप्रकृत्यादिकस्त्र्यन्तः विद्यते परन्तु अतिकुमारी इत्यत्र यः अतिक्रान्तः तस्य एव प्राधान्यं विद्यते प्राधान्यं कथम् इत्युक्ते कुमारीम् अतिक्रान्तः आगच्छति अतिराजकुमारी आगच्छति इत्युक्ते सः पुरुषः स्त्री कुमारी तावत् गृहे एव तिष्ठति एवञ्च अतिशब्दार्थस्य प्राधान्यं विद्यते कुमारी शब्दार्थस्य अप्राधान्यं विद्यते इदानीं सूत्रस्य कः अर्थः गोस्त्र्योरुपसर्जनस्य इत्यस्य स्त्रीप्रकृत्यादिकस्त्र्यन्तस्य उपसर्जनीभूतस्य ह्रस्वः तर्हि कुमारी शब्दस्य ह्रस्वः कुमारी शब्दस्य इत्युक्ते अलोन्त्यस्य अन्त्यस्य ह्रस्वः अतिकुमारी पुल्लिङ्गः भवति इदानीं सः शब्दः अतिकुमारिः रामानुजः आगच्छति लोके याः कुमार्यः सन्ति ताः सर्वाः अपि कुमारीः अतिक्रम्य अतीव सुन्दरः तिष्ठति अयं रामानुजः अतः अस्य किं नाम अतिकुमारिः रामानुजः एवमेव किल परमसौन्दर्यं किल अत्र मन्मथशावकः मन्मथशिशुः अस्य पृष्ठतः एव सर्वेपि आगच्छन्ति किल सर्वाः अपि एवमस्ति किल स्थितिः भवतु इदानीम् अतिकुमारिः इति विद्यते अवगतं वा भवतु सर् एतत् जातं मया स्वीकृतम् एतत् सूत्रमपि सूत्रार्थः स्वीकृतः भवतु राजकुमारी विद्यते काचन राजकुमारीम् अतिक्रान्तः कश्चन विद्यते राजकुमारीम् अतिक्रान्तः कश्चन विद्यते तत्र कथं सूत्रार्थ अन्वयः कथं भवति इत्युक्ते पश्य इदानीं सूत्रं किं विद्यते गोस्त्र्योरुपसर्जनस्य स्त्रीशब्दस्य कः अर्थः स्त्रीप्रकृत्यादिकस्त्र्यन्तस्य उपसर्जनीभूतस्य ह्रस्वः इति वस्तुतः अतिराजकुमारी इति सम्पूर्ण अर्थं प्रति राजकुमारी शब्दस्य अर्थः अप्रधानीभूतः तथापि राजकुमारी शब्दः स्वतः स्त्रीप्रकृत्यादिकस्त्र्यन्तः नास्ति तत्र कुमारी शब्दः एव स्त्रीप्रकृत्यादिकस्त्र्यन्तः राजकुमारी शब्दः स्त्रीप्रकृत्यादिकस्त्र्यन्तः नास्ति तर्हि अयं लक्ष्यत्वेन इदं ग्रहीतुमेव न शक्यते तर्हि अत्र कथं वा ह्रस्वः भवति इति संशयः इदानीमेव इयं परिभाषा प्रवर्तते स्त्रीप्रत्यये च अनुपसर्जनेन भवतु भोः इदानीं पश्य अतिकुमारी वा भवतु अतिराजकुमारी वा भवतु अतिकुमारी वा भवतु अतिराजकुमारी अतिराजकुमारी प्रक्रियादशायां वदामि प्रक्रियाकरणम् अतिकुमारी अतिराजकुमारी इति विद्यते उभयत्र कुमारी इदानीं गोस्त्र्योरुपसर्जनस्य इत्यत्र स्त्री इति स्त्रीप्रत्ययः निर्दिश्यते स्त्रीप्रत्ययः इति उभयत्र कुमारी शब्दात् यः ङीष् प्रत्ययः स एव गृह्यते राजकुमारी इत्यत्रापि यः शब्दः विद्यते स एव स्वीक्रियते एवञ्च स्त्रीप्रत्ययान्तः कः कुमारी स्त्रीप्रत्ययान्तत्वं कस्य आनेयं कुमारी इति भागस्य स्त्रीप्रत्ययान्तत्वम् आनेयं राजकुमारी इति भागस्य स्त्रीप्रत्ययान्तत्वम् आनेयम्
सत्यं वा? कुमारी शब्दार्थे कुमारी इति समुदायार्थः विद्यते किल, तत्र स्त्रीप्रत्ययस्य यः अर्थः स्त्रीरूपः अर्थः सः प्रधानः एव किल। राजकुमारी इत्यत्रापि स्त्रीप्रत्ययस्य अर्थः प्रधानः एव किल। तर्हि तदाद्यंशः अंशं त्यजत्वं केवलं गोस्त्र्योरुपसर्जनस्य इत्यत्र स्त्रीप्रकृत्यादिकस्त्र्यन्तस्य उपसर्जनीभूतस्य इत्यर्थः मास्तु, स्त्र्यन्तस्य उपसर्जनीभूतस्य ह्रस्वः इति कुरु। एवञ्च कुमारी इत्यपि स्त्र्यन्तं विद्यते, राजकुमारी इत्यपि स्त्र्यन्तं विद्यते, एकः अंशः गतः। तदनन्तरम् अतिशब्दार्थं प्रति कुमारी शब्दार्थः उपसर्जनीभूतः, अतिशब्दार्थं प्रति राजकुमारी शब्दार्थः उपसर्जनीभूतः। एवञ्च उभयोः ह्रस्वः। अतिकुमारिः रामानुजः, अतिराजकुमारिः गौरवः। अयं तावत् सर्वाः कुमारीः अतिक्रान्तः, अयं तावत् न केवलं कुमारीः, सर्वाः राजकुमारीः अतिक्रान्तः। अतिकुमारिः रामानुजः, अतिराजकुमारिः गौरवः। तदेव गौरवं तस्य, अत एव कक्ष्यां प्रति नागच्छति, उपरि एव तिष्ठति, उपरि एव शेते, पुनः आगत्य क्षमां न याचते, यतः राजकुमारी सम्पर्कः विद्यते किल। राजकुमारी सम्पर्कः विद्यते इति कारणात् क्षमां न याचते, अत एव गौरवं तस्य, यतः अतीव गौरवं विद्यते अतः क्षमां न याचते। भवतु, इदानीम् एवं जातं वा? एवं रीत्या उभयत्र किं वक्तव्यम् इत्युक्ते, यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयं तत्र स्त्रीप्रत्ययस्य अर्थः यदि प्रधानीभूतः तर्हि तदाद्यंशः त्यक्तव्यः। एवञ्च कुमारी शब्दः स्त्रीशब्देन कुमारी, स्त्री इति सूत्रे अस्ति, गोस्त्र्योः इति अस्ति, तत्र स्त्रीशब्देन अयं कुमारी शब्दः केन प्रकारेण गृह्यते इत्युक्ते स्त्रियन्तत्वेन गृह्यते, स्त्रीप्रकृत्यादिकस्त्रियन्तत्वेन न। तद्वत् राजकुमारी शब्दोपि स्त्रीप्रत्ययान्तत्वेन गृह्यते इति जातम्। इदानीम् अन्यः आक्षेपः आगतः। कः आक्षेपः इत्युक्ते, सः वदति त्वया किम् उक्तं, परिभाषां सम्यक् पठ। अनुपसर्जने स्त्रीप्रत्यये तदाद्यंशः त्यक्तव्यः। पुनः वदामि, अनुपसर्जनस्त्रीप्रत्ययविषये तदाद्यंशः त्यक्तव्यः। कुमारी कथमस्ति? स्त्रियन्तम् अस्ति, तदेव साधु, स्त्रीप्रकृत्यादिकस्त्रियन्तम् इत्यस्य आवश्यकता नास्ति। राजकुमारी कथमस्ति? स्त्रियन्तं विद्यते, तदेव अलं, स्त्रीप्रकृत्यादिकस्त्रियन्तम् इति कथनस्य आवश्यकता नास्ति, अङ्गीकरोमि। अतिकुमारी अतिराजकुमारी इति प्रक्रियादशायां तदाद्यंशः त्यक्तुं त्वया न शक्यते इति कश्चन आक्षिपति। किं कारणमिति सः वदति, इदानीं सम्यक् पश्य। भोः, तत्र अति इति शब्दः विद्यते, कुमारी इति एकः शब्दः विद्यते, अति इति शब्दः, राजकुमारी इति शब्दः। पश्य, अतिशब्दस्य अतिक्रान्तः इति कश्चन अर्थः विद्यते। मास्तु, अतिशब्दस्य अति इति शब्दस्य इदानीं समापयामि। अति इति शब्दस्य कश्चन अर्थः विद्यते अतिक्रान्तः, कुमारी शब्दस्य कुमारी इत्येवं कश्चन अर्थः विद्यते। अतिशब्दं त्यक्त्वा केवलं कुमारी शब्दं यदि पश्यामः तदानीं तावत् स्त्रीप्रत्ययार्थस्य प्राधान्यं विद्यते। परन्तु अतिशब्दार्थेन सह यदि पश्यामः तर्हि स्त्रीप्रत्ययार्थस्य अप्राधान्यं विद्यते। यदि अप्राधान्यं तर्हि तदाद्यंशः न त्यक्तव्यः, तदाद्यंशः योजनीयः। यदि योजयामः तर्हि किं भवति? गोस्त्र्योरुपसर्जनस्य इति सूत्रस्य एवम् अर्थः भवति, स्त्रीप्रकृत्यादिकस्त्रियन्तस्य उपसर्जनीभूतस्य ह्रस्वः इत्युक्ते कुमारी शब्दस्य विषये श्रमः नास्ति। राजकुमारी शब्दविषये, यतः राजकुमारी शब्दः स्त्रियन्तः, स्त्रीप्रकृत्यादिकस्त्रियन्तः नास्ति, तदाद्यंशः त्यक्तः इति कृत्वा एतावत्पर्यन्तं कथा वर्णिता त्वया, इदानीं न कर्तुं शक्यते किल इति पृच्छति। तदानीमेव आसक्तिन्यायं प्रसरति, आसक्तिन्यायः प्रसरति। सत्यं, यद्यपि पश्य, यस्य समुदायस्य स्त्रीप्रत्ययान्तत्वम् आनेयं
गोस्त्योरुपसर्जनस्य इत्यत्र स्त्री इति शब्दः निर्दिष्टः तेन शब्देन स्त्रीप्रत्ययान्तत्वेन कश्चन ग्राह्यः स्त्रीप्रत्यय कः कुमारी राजकुमारी एवञ्च यस्य शब्दस्य स्त्रीप्रत्ययान्तत्वं वस्तुतः कुमारी शब्दस्यापि स्त्रीप्रत्ययान्तत्वं विद्यते राजकुमारी शब्दस्यापि स्त्रीप्रत्ययान्तत्वं विद्यते कुमारी शब्दस्य स्त्रीप्रकृत्यादिकत्वम् अस्ति राजकुमारी शब्दस्य स्त्रीप्रकृत्यादिकत्वं नास्ति तावदेव परन्तु स्त्रीप्रत्ययान्तत्वरूपः अंशः उभयत्र विद्यते उभयत्र आनेयं विद्यते तादृशसमुदाय अर्थं प्रति स्त्रीप्रत्ययार्थस्य प्राधान्यं विद्यते वा न वा इत्येव अस्माभिः चिन्तनीयं तर्हि कुमारी राजकुमारी इति उभयत्र नीष् प्रत्ययार्थस्य प्राधान्यमेव विद्यते यद्यपि आतिशब्दार्थं प्रति यद्यपि उभयत्र प्राधान्यं नास्ति उभयोः तथापि स्वकीयसमुदायं प्रति यदि पश्यामः तर्हि उभयोः अपि प्राधान्यं विद्यते इति कारणात् अत्र वस्तुतः कथं विद्यते इत्युक्ते अयं स्त्रीप्रत्ययः अनुपसर्जनरूपः एव प्रधानरूपः एव परन्तु सम्पूर्णः अर्थः अतिशब्दार्थं प्रति उपसर्जनीभूतः एवञ्च अंशद्वयं विद्यते यथा वा अयं स्वगृहे तावत् दासः विद्यते ग्रामे तावत् स्वामी विद्यते स्वगृहे तावत् पत्नीदासः विद्यते ग्रामम् आगत्य तावत् स्वामी विद्यते तद्वत् अथवा स्वगृहे स्वामी विद्यते ग्रामे तावत् दासः विद्यते तद्वत् कुमारी इति शब्दार्थं प्रति शब्दार्थम् आनीय इति पश्यामः प्राधान्यं विद्यते अतिशब्दार्थं प्रति एतादृश समुदायस्य अप्राधान्यात् ह्रस्वः भवति इति अन्यः विषयः अवगतं वा अतः अतिराजकुमारिः इत्यत्र अतिशब्दार्थं प्रति राजकुमारी शब्दार्थस्य अप्राधान्येपि राजकुमारी शब्दार्थं प्रति स्त्रीप्रत्ययार्थस्य प्राधान्यात् तत्र तदाद्यंशः न भवति एवञ्च गोस्त्योरुपसर्जनस्य इति सूत्रस्य अर्थकरणवेलायां स्त्री इत्युक्ते स्त्रियन्तस्य इत्येव अर्थः तदा सर्वं सङ्गच्छते उपरि तेन अधिराजकुमारिः इत्यादौ राजकुमारी शब्दार्थस्य अतिशब्दार्थं प्रति उपसर्जनत्वेपि तदर्थं प्रति अनुपसर्जनत्वात् तदादिनियमाभावेन ह्रस्वसिद्धिः अत एव अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वम् असम्भवात् तत्र उपसर्जनम् इति अन्यत् एकम् उपसर्जनम् इति काचन संज्ञा विद्यते प्रथमानिर्दिष्टं समास उपसर्जनम् इति समासप्रकरणं विद्यते किल समासप्रकरणे बहूनि सूत्राणि सन्ति तेषु सूत्रेषु यानि यानि पदानि प्रथमाविभक्त्यन्तत्वेन निर्दिष्टानि तेषां किं नाम उपसर्जनं प्रथमानिर्दिष्टं समासे उपसर्जनम् उदाहरणं पश्य एकं समाससूत्रं वदामि द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति विद्यते एकमेव सूत्रं पदद्वयं विद्यते द्वितीया इति एकं पदं श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति अन्यत् पदं द्वितीया इति पदं प्रथमाविभक्त्यन्तं श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति पदं तावत् तृतीयाविभक्त्यन्तम् इदं समासप्रकरणं समासप्रकरणे अनयोः उभयोः पदयोः मध्ये प्रथमाविभक्त्यन्तं किम् अस्ति द्वितीया इति विद्यते एवञ्च द्वितीया इति शब्देन ये ये शब्दाः निर्दिष्टाः तेषां सर्वेषाम् उपसर्जनम् इति नाम ननु तथा नास्ति एतत् तावत् शास्त्रीयम् उपसर्जनं किं शास्त्रे काचन संज्ञा विद्यते कृष्णं श्रितः कृष्णं द्वितीयान्तं विद्यते श्रितः तत्तावत् प्रथमान्तं विद्यते इदानीं पश्य प्रयोगे तावत् कृष्णम् इति पदं द्वितीयान्तं श्रितः इति पदं प्रथमान्तं सूत्रं तावत् सम्यक् शृणु सूत्रं तावत् कृष्णमिति द्वितीयान्तं पदं द्वितीया इति प्रथमान्तपदेन निर्दिशति श्रितः इति प्रथमान्तं पदं श्रितादिभिः इति तृतीयान्तत्वेन निर्दिशति एवञ्च एतादृशयोः मध्ये सूत्रे
प्रथमाविभक्त्यन्तेन पदेन यत्पदं निर्दिष्टं तस्य किं नाम उपसर्जनमिति नाम यस्य उपसर्जनमिति नाम स एव समासवेलायां पूर्वत्र प्रयोक्तव्यः कृष्णं श्रितः इति विग्रहः कृष्णश्रितः इति वक्तव्यम् अथवा श्रितकृष्णः इति वक्तव्यम् इति संशयः भवति किल अनेन आह्वयामि किं जातं तत्र प्रथमान्ते पश्य एतादृशम् उभयो इदं कृष्णं श्रितः इति विग्रहः उच्यते तर्हि समासवेलायां कृष्णश्रितः इति प्रयोक्तव्यम् अथवा श्रितकृष्णः इति प्रयोक्तव्यम् इति अस्माकं संशयः स्यात् किल तदर्थं पाणिनिः एवं वदति समासप्रकरणे यानि यानि पदानि अहं प्रथमाविभक्त्यन्तेन पदेन निर्दिशामि तेषाम् उपसर्जनमिति नाम येषाम् उपसर्जनमिति संज्ञा अस्ति ते तावत् समासवेलायां पूर्वत्र प्रयोक्तव्याः एवञ्च अतः कृष्णश्रितः इत्येव प्रयोगः तादृश उपसर्जनं तथापि शास्त्रीयम् उपसर्जनं व्याकरणशास्त्रे प्रसिद्धा उपसर्जनसंज्ञा लोके तावत् उपसर्जनशब्दस्य अप्रधानः इत्यर्थः अस्यां परिभाषायां स्त्रीप्रत्यये च अनुपसर्जनेन इत्यत्र अनुपसर्जनशब्देन अनुपसर्जनघटक उपसर्जनशब्देन शास्त्रीयः ग्राह्यः अथवा लौकिकः ग्राह्यः इति संशयः तदानीं नागेशः वदति शास्त्रीयः अत्र न सम्भवति इति कारणात् अत्र लौकिकः एव उपसर्जनशब्दः ग्राह्यः समाप्तं वा अस्याः प्रत्यग्रहणे इत्यस्य अपवादत्वात् एकवाक्यतापन्नत्वाच्च अत्रापि ग्रहणपदसम्बन्धेन स्त्रीप्रत्ययसामान्यग्रहणे तद्विशेषेण प्रवृत्तिः भवतु इयं परिभाषा कस्याः अपवादरूपेण पठ्यते प्रत्ययग्रहणपरिभाषायाः अपवादरूपेण पठ्यते तत्र उत्सर्गसमानदेशाः अपवादाः इति न्यायः किम् उत्सर्गसमानदेशाः अपवादाः इति प्रवृत्तिवेलायाम् उत्सर्गशास्त्रस्य अपवादशास्त्रस्य च एकविषये एव प्रवृत्तिः इत्युक्ते प्रवृत्ति आरम्भवेलायां तदनन्तरं तावत् कुत्रचित् उद्देश्यानां मध्ये केषुचित् प्रदेशेषु उत्सर्गः प्रवर्तते केषुचित् अपवादः अवगतं वा उत्सर्गसमानदेशाः अपवादाः एवञ्च इयं परिभाषा तस्याः अपवादरूपेण विद्यते इति कारणात् प्रत्ययग्रहणे तत्र प्रत्ययग्रहणे इति शब्दस्य विद्यमानत्वात् यत्र सूत्रे प्रत्ययग्रहणं विद्यते तत्र एव इयं परिभाषा भवति एवञ्च स्त्रीप्रत्ययग्रहणे स्त्रीप्रत्यय इत्युक्ते स्त्रीप्रत्ययग्रहणे इति एवञ्च स्त्रीप्रत्ययग्रहणं च द्वेधा भवति स्त्रीप्रत्ययग्रहणं द्वाभ्यां प्रकाराभ्यां पश्य माणवकस्य आह्वानं द्वाभ्यां प्रकाराभ्यां माणवकस्य आह्वानं भवति माणवक अत्र आगच्छ इत्युक्ते अपि माणवकस्य आह्वानं राघव अत्र आगच्छ इत्युक्ते अपि माणवकस्य आह्वानं तद्वत् स्त्रीप्रत्ययस्य ग्रहणं द्वाभ्यां प्रकाराभ्यां सामान्यतया स्त्रीप्रत्ययः इति निर्देशः ङीष् ङीप् टाप् इति स्त्रीप्रत्ययविशेषं निर्दिश्य पठ अस्याश्च प्रत्ययग्रहणे इत्यस्य अपवादत्वात् इत्युक्ते इयं परिभाषा प्रत्ययग्रहणपरिभाषायाः अपवादभूता इति कारणात् एकवाक्यतापन्नत्वाच्च एवञ्च तया परिभाषया सह अस्याः एकवाक्यता भवति इति कारणात् अत्रापि ग्रहणपद इत्युक्ते स्त्रीप्रत्ययग्रहणे इति पदसम्बन्धः भवति तेन स्त्रीप्रत्ययसामान्यग्रहणे तद्विषये यथा सामान्यग्रहणं स्त्रीप्रत्ययः गोस्त्र्योरुपसर्जनस्य इत्यत्र स्त्रीप्रत्ययः सामान्यतया गृहीतः तत्र ङीष् इति सर्व ज्ञाप्रातिपदिकात् इति सर्वत्र तावत् विशेषग्रहणम् उभयत्र इयं परिभाषा प्रवर्तते प्रवृत्तिः न तु स्त्रीप्रत्यय स्त्रीप्रत्यय अस्त्रीप्रत्यय सामान्यग्रहणं विद्यते इदानीं पश्य
माणवकस्य हे माणवक अत्र आगच्छ इत्यपि आह्वानं भवति राघव अत्र आगच्छ इत्यपि आह्वानं भवति इत्युक्ते इदं तावत् माणवकभिन्न समानभूतम् आह्वानम् इत्युक्ते पशोः आह्वानमपि एवं भवति एवञ्च माणवकस्य आह्वानं त्रिभिः प्रकारैः भवति हे माणवक अत्र आगच्छ राघव अत्र आगच्छ इति वक्तुं शक्यते वा न सः मां ताडयेत् सर् द्वावेव प्रकारौ तृतीयः प्रकारः तावत् माणवक अमाणवकसाधारणः अवगच्छसि वा एवञ्च स्त्रीप्रत्ययसामान्यग्रहणे स्त्रीप्रत्ययविशेषग्रहणे च इयं परिभाषा प्रवर्तते स्त्रीप्रत्यय अस्त्रीप्रत्ययसामान्यग्रहणे तावत् इयं परिभाषा न प्रवर्तते कुत्र इत्युक्ते प्रत्ययस्य इति एकं सूत्रं प्रत्ययात् इति एकं सूत्रं प्रत्यय इत्युक्ते तत्र अन्येपि प्रत्ययाः गृहीतुं शक्यन्ते स्त्रीप्रत्ययाः अपि गृहीतुं शक्यन्ते सामान्यग्रहणं तत्र इयं परिभाषा प्रवर्तते वा न प्रवर्तते ध्वनिदञ्च इदम् अर्थवत् सूत्रे भाष्ये अर्थवदधातुर प्रत्ययः प्रातिपदिकमिति सूत्रे एतत् सर्वं ध्वनितम् अस्याः परिभाषायाः अर्थः विस्तृततया उक्तः इति समाप्तं वा इयञ्च वाचनिक्येव न्यषः इति सूत्रे भाष्ये इयं परिभाषा कथम् इत्युक्ते अस्माकं पाणिनीयव्याकरणशास्त्रं कथम् इयं परिभाषा प्रविष्टवती इति पृष्टे किं ज्ञापिता वा पाणिनि आचार्येण कुत्रापि ज्ञापिता वा इयं परिभाषा न न्यायसिद्धा वा लोकन्यायसिद्धा वा न अपि तु वाचनिकी इत्युक्ते वचनरूपेण पठिता स्वयमेव येनां परिभाषां पठितवान् कुत्र अर्थवदधातुरप्रत्ययप्रातिपदिके इति सूत्रे भाष्ये पठिता तदेव किल इयं च वाचनिकी एव न्यषः इति सूत्रे भाष्ये किं इयं च वाचनिकी एव शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रे तदेव शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रे भाष्यकारः येनां परिभाषां वचनरूपेण पठितवान् शीलमों नत्वा साम्बं शिवं ब्रह्मनागेश कुरुते सिद्धिः